ॐ राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ कर्मणा प्रजया धनेन त्यागेन नैते अमृतत्वमानसो फलेन नातं निहितं गुहायां युद्धाभवेतद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे दहरं विपापं परमेश्वरभूतं यः पुण्डरीकं पुरमध्यसद्ग्रस्तं तत्रापि दहरं मरणं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तं ननुभाति सर्वम् तस्य भासा सर्वमिदं विभाति। बोलिए प्रेम से श्री सद्गुरुनाथ महाराज की जय। बोलिए प्रेम से वेद